श्रीगुरुभ्यो नमः। एतावता विचाराः उक्ताः। अधिकरणस्वरूपम् इदानीं प्रदर्शनीयम्। शास्त्रयोनित्वाधिकरणे विषयवाक्यम् इदमेव अस्य महतो भूतस्य निश्वसितमेतत् यदुर्वेदः इत्यादि बृहदारण्यकवाक्यं विषयः। तत्र इदं वाक्यं वेदकर्तृत्वेन हेतुना परमात्मनः सर्वज्ञत्वम् उक्त्वा पूर्वाधिकरणोक्तं लक्षणं समर्थयति वा न वा, दृढयति वा न वा, दृढयितुम् आरभ्यते इति खलु उक्तं। तर्हि दृढयति वा न वा इति सन्देहः। सर्वज्ञत्वम् उक्त्वा पूर्वाधिकरण उक्तं जगज्जन्मादिकारणत्वरूपं ब्रह्मलक्षणं दृढयति न वा इति सन्देहः। नैव दृढयति। यदि वेदकर्तृत्वेन सर्वज्ञत्वं वदेत् तर्हि वेदस्य अपौरुषेयत्वभङ्गादिना वेदस्य नित्यत्वप्रसिद्धिभङ्गाच्च वेदकर्तृत्वेन सर्वज्ञत्वं नैव साधयितुं शक्यते। यदि सर्वज्ञत्वं न भवति तर्हि सर्वजगत्कर्तृत्वमपि निरूपयितुं न शक्यते। तस्मात् जगज्जन्मादिकारणत्वरूपं लक्षणं नैव सिद्ध्यति इत्येव इति कृत्वा आक्षेपसङ्गत्या पूर्वपक्षः पूर्वाधिकरण उक्तम् आक्षिप्य पूर्वपक्षः क्रियते। पूर्वाधिकरणसिद्धान्तम् आक्षिप्य पूर्वपक्षः क्रियते। तर्हि आक्षेपिकी संगतिः। सिद्धान्तस्तु अवश्यं दृढयत्येव। यतः वेदकर्तृत्वेन सर्वज्ञत्वे उक्ते सत्यपि वेदस्य अपौरुषेयत्वभङ्गो नास्ति। नित्यत्वञ्च ध्वंसाप्रतियोगित्वं नित्यत्वं नापेक्ष्यते। आनुपूर्व्याः नियतत्वमेव अपेक्ष्यते। एवञ्च नियतानुपूर्वी रचनाय अपेक्षितं ज्ञानं परमात्मनः सिद्ध्यति। तावता वेदस्य अपौरुषेयत्वभङ्गो नास्ति आनुपूर्वी वैजात्याभावात्। एवञ्च परमात्मनः वेदकर्तृत्वं स्वीकृत्यापि किम् अपौरुषेयत्वम् अस्माभिः समर्थयितुं शक्यते इति सिद्धान्तश्च उक्तः। पूर्वपक्षे सिद्धान्ते च फलभेदः वक्तव्यः। पूर्वपक्षे फलं लक्षण असिद्धिः, लक्षणस्य असम्भवः। यतः सर्वज्ञत्वं न उपपादयितुं शक्यते वेदकर्तृत्वेन इति कृत्वा इदं सर्वजगत्कारणत्व असम्भवः। सिद्धान्ते तु तत् सम्भवः इति एवं फलभेदः इति अधिकरणं जातम्। अत्र अस्माकं सुहृदः परे वेदान्तिनः एकम् आक्षेपं कुर्वन्ति। सर्वत्र इमम् आक्षेपं ते प्रदर्शयन्ति। आक्षेपसङ्गत्या यत्र अधिकरणान्तरं प्रवर्तते तत्र अधिकरणान्तरम् इति कुतः व्यवहारः? तस्यैव अधिकरणस्य शेषः इति कुतो नोच्यते इति अत्र अधिकरणान्तरत्वकल्पना एव अनुपपन्ना इति ते आक्षिपन्ति। पश्यन्तु, एकः सिद्धान्तः एकस्मिन् अधिकरणे उच्यते, तत्र एका युक्तिश्च प्रदर्श्यते। तदुपरि पुनः एकः आक्षेपो भवति चेत् तत् तत्रैव समाधेयम्। एवं खलु? उपरि उपरि आशङ्काः भवन्त्येव। इदानीं जगत्कारणत्वान्यथानुपपत्या सर्वज्ञत्वम् अपेक्ष्यते। तत् सिद्ध्यति वा न वा? यदि न सिद्ध्येत् तर्हि जगत्कारणत्वम् उक्तं समर्थितं न भवति। कथं तर्हि सर्वज्ञत्वम् इति तत्रैव पृष्ट्वा तत्रैव समाधानं दीयते इति खलु भाति। तर्हि शास्त्रग्रन्थेषु उपरि उपरि पृष्ट्वा आक्षेपं कृत्वा समाधानानि दीयमानानि भवन्ति इति कृत्वा अयम् अन्यो विचारः इति न भवति। इत्युक्ते अध्यायान्तरम् इति नोच्यते खलु। यदि सामान्यग्रन्थेषु तदुपरि एका पुनः आशङ्का क्रियते तर्हि तस्मिन्नेव तस्य प्रवेशः इतिवत् अत्रापि
शास्त्रयोनित्वादिति जन्माद्यस्य जन्माद्यधिकरणस्यैव शेषः सूत्रद्वयं मिलित्वा एकमेव अधिकरणं भवतु एतादृशम् आक्षेपं कुर्वन्ति तत्र सर्वत्र वक्तव्यं समाधानम् इदमेव अधिकरणान्तरमिति कुतः उच्यते इत्युक्ते यद्यपि पूर्वोक्तसिद्धान्तस्य उपरि आक्षेपं कृत्वा समाधानं दीयते इत्येव परन्तु इदं च समाधानं दीयमानम् इदं समाधानं पश्यतु अधिकरणं किमर्थं प्रवृत्तं न्यायव्युत्पादनार्थं खलु श्रुतितात्पर्यनिर्णायकन्यायव्युत्पादनार्थम् इति वक्तव्यं तर्हि आचार्य भवतः ध्वनिः सम्यक् न श्रूयते ध्वनिः सम्यक् न श्रूयते वा कुतः न श्रूयते उपरि आक्षेपे प्रवृत्ते तस्य परिहाराय यः हेतुः सः श्रुत्यन्तरतात्पर्येण सम्पादनीयः अयं हेतुः किल तर्हि पूर्वोक्त आक्षेपस्य इत्युक्ते पूर्वोक्तसिद्धान्तस्य उपरि क्रियमाणस्य आक्षेपस्य परिहाराय अपेक्षितस्य हेतोः श्रुत्यन्तरतात्पर्यनिर्णायकन्यायान्तरेण व्युत्पादनीयत्वं यत्र भवति तत्र अधिकरणान्तरत्वम् इत्येव मया उक्तम् अवगम्यते वा पुनः वदामि अधिकरणान्तरमिति कुतः उच्यते इत्युक्ते इदानीं सर्वज्ञत्वं दृढयितव्यं तत् कथं दृढयितव्यम् इत्युक्ते तदर्थम् अस्य महतो भूतस्य इति वाक्यं परीक्षणीयम् अस्य वाक्यस्य परीक्षां कृत्वा तस्य तात्पर्यं प्रथमतः निर्धारणीयम् इत्युक्ते अयं सिद्धो हेतुर्नास्ति सिद्धेन केनचित् हेतुना यदि आक्षेपस्य परिहारः सम्भवति तर्हि सः आक्षेपः सः परिहारश्च तस्मिन्नेव अधिकरणे योजनीयः उपरि कश्चित् आक्षेपः क्रियते झटिति अधिकरणान्तरम् इति न भवति आक्षेपस्य निरासाय यो हेतुः प्रयोक्तव्यः सः सिद्धश्चेत् तस्मिन्नेव अधिकरणे तस्य योजनं परन्तु इदानीं तथा नास्ति अयञ्च हेतुः सम्पादनीयः वर्तते किं वेदकर्तृत्वेन सर्वज्ञत्वम् इति वेदकर्तृत्वेन सर्वज्ञत्वं कुत्र कस्मात् कस्य वाक्यस्य तात्पर्यानुसारेण सम्पादनीयम् इत्युक्ते अस्य महतो भूतस्य इति वाक्यान्तरस्य तात्पर्यं परीक्ष्य तस्य वाक्यान्तरस्य तात्पर्यं सिद्धं वा न सिद्धं विचारणीयमस्ति न्यायान्तरेण व्युत्पादनीयमस्ति एवञ्च वाक्यान्तरस्य तात्पर्यं न्यायान्तरेण व्युत्पाद्य ततः हेतुं सम्पाद्य तेन हेतुना यदा आक्षेपस्य परिहारः कर्तव्यः तर्हि तदा वाक्यान्तरस्य विचारः एव ततो गत्वा जातः इति कृत्वा अधिकरणान्तरम् इति अत्र इदानीं कः न्यायः अस्माभिः प्रयुज्यते इत्युक्ते न्यायो नाम अत्र उपपत्तिरेव याः उपपत्तयः इदानीं वेदस्य अपौरुषेयत्वभञ्जनं विनैव परमात्मकर्तृकत्वं वेदस्य समर्थयितुम् अस्माभिः चिन्तिताः ताः सर्वा एव उपपत्तयः न्यायशब्देन गृह्यन्ते इति एकमेव इति नास्ति सजातीयं भवेत् कदाचित् अनेकानि भवन्ति वाक्यानि इदानीं ब्रह्मणः अभिन्ननिमित्तोपादानकारणत्वं प्रतिपाद्यते प्रकृतिश्च प्रतिज्ञादृष्टान्तानुपरोधात् इत्यग्रिमे कस्मिंश्चित् अधिकरणे तस्मिन् अधिकरणे किं विषयवाक्यम् इति पृष्टे ब्रह्मणो जगत्कारणत्वप्रतिपादकानि सर्वाणि वाक्यानि विषयः इत्येव उच्यते सर्वाणि वाक्यानि विषयः परन्तु एकरूपेण अनुगतानि तथा अपेक्षते एवं तदानीं तथा सिद्ध्यत्येव अत्रापि पश्यतु यद्यपि अस्मिन् एकैकस्मिन् अधिकरणे एकैकं वाक्यम् उत्थाप्य पूर्वपक्षसिद्धान्तादिकं प्रदर्श्यते विचारः प्रदर्श्यते परन्तु इयं उत्तरमीमांसा किमर्थम् आगता सर्वेषां वेदान्तवाक्यानां तात्पर्यनिर्णयाय खलु तर्हि सर्वाणि वेदान्तवाक्यानि अत्र न विचारितानि कथमेवं न्यूनता भवति वा इत्युक्ते न भवति समानपूर्वपक्षसिद्धान्ताभ्यां
विचारणीयानि तत् सजातीयानि वाक्यानि सर्वाण्यपि तत्र विषय एव तस्य प्रतिनिधित्वेन एकं वाक्यम् अस्माभिः उदाहरणत्वेन स्वीकृत्य विचारः प्रदर्श्यते अस्माभिः कदाचित् वाक्यान्तरं दृश्यते तत्रापि समानः प्रश्नः भवति पूर्वपक्षोपि एवमेव भवति सिद्धान्तोपि एवमेव भवति न्यायोपि एवमेव भवति चेत् तदपि वाक्यम् अस्य विषयः इत्येव उदाहरणार्थम् एकं प्रदर्शितम् इत्येव तस्मात् एकमेव विषयवाक्यम् इति तु नास्ति समानपूर्वपक्ष सिद्धान्तन्यायादिना चिन्तनीयानि सर्वाणि वाक्यानि विषयः इत्येव तत्रापि एवं सत्यं तया श्रुत्या उक्तं तस्याः श्रुतेः तात्पर्यं निर्णीतप्रायं परन्तु यदा पुनः शङ्का भवति सर्वज्ञत्वं विना कथं सर्वजगत्कारणत्वम् इति सर्वज्ञत्वं जगत्कारणत्वे सिद्धे सर्वज्ञत्वम् आक्षिप्यते नाम अर्थात् लभ्यते परन्तु अर्थात् कदा लभ्यते अर्थात् किञ्चित् लभ्यते इति कदा वदामः मानान्तरविरोधाभावे मानान्तरविरोधे सत्यपि अर्थात् आक्षेपः सम्भवति वा न सम्भवति अत्र मानान्तरविरोधो वर्तते कुतः सर्वान्तर्गतस्य वेदस्य कारणं परमात्मा न भवति कुतः यदि स्यात् तर्हि अपौरुषेयत्वभङ्गो भवति तस्मात् सर्वजगत्कारणत्वं वक्तुं न शक्यते सर्वज्ञत्वमपि न वक्तुं शक्यते इत्यादि आक्षेपाः सम्भवन्ति उपरि एव आक्षेपाः तर्हि पूर्वपक्षिणा प्रश्नः क्रियते सिद्धान्तिना यद् उक्तं तदा इदानीं पूर्वपक्षो न सम्भवति इति न प्रष्टव्यं सिद्धान्तिना यद् वक्ष्यते तदादाय पूर्वपक्षो न सम्भवति इति वक्तुं शक्यते वा पूर्वपक्षिणा एका युक्तिः प्रदर्श्यते तावदेव तया युक्त्या यदा पर्यालोच्यते तर्हि सर्वज्ञत्वं न सिद्ध्यति सर्वजगत्कारणत्वमपि न सिद्ध्यति तत् परिहर्तव्यं तदर्थमेव अधिकरणान्तरम् आरब्धं तावदेव एतावता अयं विचारः जातः परन्तु अस्मिन् अधिकरणे वर्णकद्वयं वर्तते वर्णकद्वयम् इति व्यवहारः वर्णकद्वयं नाम किम् इति चेत् विद्यमानमेव सूत्रं द्वेधा योजनीयमस्ति नाम अधिकरणद्वयम् इव वर्तते शास्त्रयोनित्वाधिकरणं नाम अधिकरणद्वयमिव तिष्ठति एकस्यैव सूत्रस्य अधिकरणद्वये तात्पर्यं नाम विचारद्वयम् अत्र क्रियते इत्येव प्रत्येकम् अङ्गानि वक्तव्यानि एकः विचारस्तु जातः तदनुसारेण सूत्रयोजनापि जाता शास्त्रस्य वेदस्य योनिः कारणं परमात्मा इति निर्णीतम् इदानीं पुनरपि प्रकारान्तरेण अधिकरणं विरच्यते प्रकारान्तरेण इत्युक्ते आक्षेपान्तरं पुरस्कृत्य पुनः पूर्वपक्षान्तरं कृत्वा तस्य सिद्धान्तप्रतिपादनार्थम् इदमेव सूत्रम् उपयुज्यते किं तत् प्रमाणप्रदर्शनाय लक्षणमुक्तं तावता विचारणीयम् इति न सिद्ध्यति वेदान्तवाक्यानि लक्षणम् उक्तमित्येतावता विचारणीयानि न भवन्ति प्रमाणं किम् इति वक्तव्यं पश्यन्तु ब्रह्मविचारः कर्तव्यः इत्युक्तं ब्रह्मविचारः मुमुक्षुणा कर्तव्यः साधनचतुष्टयसम्पन्नेन ब्रह्मविचारः कर्तव्यः ब्रह्मविचारः कथं कर्तव्यः इत्युक्ते यत् ब्रह्मणि प्रमाणं तदादाय विचारः कर्तव्यः ब्रह्मणि किं प्रमाणं यदि श्रुतिरेव प्रमाणं तर्हि श्रुतिवाक्यानि विचारणीयानि भवन्ति यदि तु ब्रह्मणो जगत्कारणत्वम् अनुमानगम्यम् इत्युच्यते तर्हि अनुमानमेव विचारणीयं भवति तर्हि अत एव द्वितीयसूत्रे किमुक्तं ननु अनुमानमेव प्रदर्शितमिदं जगज्जन्मादिकारणत्वं इति पृष्ट्वा न
वेदान्तवाक्यकुसुमग्रथनार्थत्वात् सूत्राणां सत्सु तु वेदान्तवाक्येषु अनुमानमपि तत् अविरोधिप्रमाणं भवतु न निवार्यते अपि तु अपेक्षते एव इत्यादिकम् उक्तम्। एवञ्च अनुमानम् अत्र स्वतन्त्रं प्रमाणं न भवति ब्रह्मनिरूपणे, ब्रह्मस्वरूपनिरूपणे, किन्तु श्रुतिरेव इति समर्थितं खलु। इदञ्च समर्थनम् इदानीं वस्तुगत्या अस्य अधिकरणस्य विषयः। तर्हि भाष्यकाराः किमर्थम् इदं सर्वं तत्र लिखन्ति इत्युक्ते सत्यमेव तत्र अत्रैव सिद्धः विषयः प्रसङ्गात् तत्र तैः लिखितमित्येव। वस्तुगत्या जन्माद्यस्य यतः इति अधिकरणस्य शेषविचारः प्रासङ्गिको विचारः सः, अनुमानं प्रमाणं भवति वा न वा इत्यादिकं सूत्रकारेण वक्तव्यं खलु। तत् सूत्रकारेण इदानीमेव उच्यते किं प्रमाणं, लक्षणं तु तत्र उक्तं, प्रमाणं किम् इत्युक्ते वेदान्ता एव प्रमाणम् इति वक्तव्यं। तदर्थम् इदानीम् अन्यो विचारः आरभ्यते। अथवा इति भाष्यं पठामः। अथवा इत्युक्ते एतावत्पर्यन्तं कृतः विचारः सम्यक् न इति न, एतावत्पर्यन्तं कृते विचारे ईषद् अस्वारस्यं भवति इति कृत्वा विचारान्तरं प्रदर्श्यते इति न। एतावत्पर्यन्तं कृतं यत् तत् पूर्वपक्षसिद्धान्तादिकं सम्यगेव, प्रकारान्तरेणापि इदं चिन्तनीयमस्ति, इदं सूत्रं विचारणीयमस्ति। कथं यथोक्तं ऋग्वेदादिशास्त्रं योनिः कारणम् अस्य ब्रह्मणः यथावत् स्वरूपाधिगमे। इदानीं सूत्रस्य अर्थान्तरं प्रदर्श्यते। शास्त्रयोनित्वादिति सूत्रं, शास्त्रं योनिः यस्य तत् शास्त्रयोनि नपुंसकलिङ्गं, तस्य भावः शास्त्रयोनित्वम्। अत्र योनिशब्दस्य ज्ञापकम् इत्यर्थः। पूर्वं कारकहेतुः, शास्त्रस्य योनिः परमात्मा इत्युक्ते वेदस्य कर्ता वेदकर्तृत्वं, तत्र कर्तृत्वरूपं कारणत्वं तत्र योनिशब्देन उच्यते प्रथमपक्षे, प्रथमवर्णके। द्वितीयवर्णके वर्णकं नाम वर्णयति इति वर्णकं, पुनः विचारान्तरं वर्णयति। द्वितीयवर्णके शास्त्रं योनि यस्य तत्, शास्त्रं योनिः यस्य तत्, योनिः इति नित्यपुल्लिङ्गशब्दः। शास्त्रं योनिः यस्य तत् शास्त्रयोनि परमात्मा, शास्त्रैकप्रमाणकम् इत्यर्थः। प्रमाणकं योनिशब्देन ज्ञापकहेतुः उच्यते। ज्ञापकहेतुः नाम प्रमाणम् इत्यर्थः, ज्ञापकहेतुर्नाम प्रमाणम् इत्यर्थः। तर्हि योनिशब्दः इदानीं प्रमाणपरः। एवञ्च शास्त्रं प्रमाणं यस्य ब्रह्मणः स्वरूपाधिगमे, यथावत् स्वरूपाधिगमे, यथा कथञ्चित् स्वरूपाधिगमस्तु अनुमानेनापि भवेत्, यथावत् स्वरूपाधिगमस्तु श्रुत्या एव भवति इति आशयः। तदुच्यते यथोक्तं ऋग्वेदादिशास्त्रं योनिः कारणं प्रमाणं, कारणमित्यस्य प्रमाणं ज्ञापकहेतुः अस्य ब्रह्मणः यथावत् स्वरूपाधिगमे। शास्त्रादेव प्रमाणात् जगतः जन्मादिकारणं ब्रह्म अधिगम्यते इत्यभिप्रायः। शास्त्रादेव अधिगम्यते न तु प्रमाणान्तरेण इति कृत्वा शास्त्रमेव प्रमाणम्। तदेव मया उक्तं। वस्तुगत्या तस्य अधिकरणस्य किं भवति, अङ्गभूतः विचारो न सः, प्रसङ्गात् भाष्यकारी तत्र सः आनीतः तावदेव। अनुमानमेव खलु इदं प्रदर्शितं। पूर्ववर्णके किं प्रदर्शितं नोक्तं। जन्माद्यस्य यतः इत्यत्र भाष्यकारैः विचारप्रदर्शितः, स च विचारः अस्मिन् अधिकरणे सिद्धम् अंशम् आदाय विचारप्रदर्शितः। भाष्यकारैः खलु उक्तः, सूत्रकारैरुक्तं वा? सूत्रकारैः अनुमानं प्रमाणम् इति वा किमपि नोक्तं। तर्हि सूत्रकारैर्वक्तव्यं खलु।
सूत्रकारैर्नोच्येत तर्हि भाष्यकारैरपि कथम् उच्येत तत्र भाष्यकारैस्तु विचारः सर्वोऽपि तत्र प्रदर्शितः वस्तुगत्या सह प्रदर्शितः विचारः एतदधिकरणसिद्धम् अंशम् आदाय कृतः तत्र प्रदर्शितः तस्याः आशङ्कायाः तत्रैव पुरस्फूर्तिकत्वात् अनुमानमेव खलु इदम् उक्तम् इति शङ्का झटिति जायते तत्र जन्माद्यस्य यतः इति श्रुत्वा तर्हि जन्माद्यस्य यतः इति लक्षणप्रदर्शनेन सूत्रकारः ब्रह्मणि प्रमाणं किमपि सूचितं भवति सूत्रकारेण किमपि सूचितं भवति तत् सूचितं प्रमाणं किम् अनुमानमेव स्यात् यतः जन्मादिकारणत्वेन रूपेण अनुमानेन खलु नैयायिकाः साधयन्ति इति प्रसिद्धं परमात्मस्वरूपं तर्हि लक्षणकथनमुखेन सूत्रकारः अनुमानमेव प्रमाणं सूचितवान् स्यात् इति मत्वा केनचित् प्रश्नः कृत इव तत्र प्रश्नमुत्थाप्य तथा नास्ति इति भाष्यकारैरुक्तं तथा नास्ति इति भाष्यकारैः कथं निश्चितम् इत्युक्ते सूत्रकार एव इदानीं प्रमाणं वेदान्तवाक्यमेव प्रमाणम् इति प्रदर्शयिष्यति अग्रिमे सूत्रे इति तर्हि तदिदानीं वक्तव्यम् एवञ्च अस्मिन् अधिकरणे स्थितमेव अंशम् आदाय भाष्यकारैस्तत्र समर्थनं कृतं वेदान्तवाक्यान्येव प्रमाणं न तु अनुमानम् इति रीतिः अवगता खलु एवमेव तस्मात् शास्त्रमेव प्रमाणं शास्त्रं किं शास्त्रम् उदाहृतं पूर्वसूत्रे यतो वा इमानि भूतानि जायन्ते इत्यादि इदमेव शास्त्रम् एतादृशं शास्त्रमेव प्रमाणं न तु स्वातन्त्र्येण अनुमानं तत्र स्वरूपाधिगमे नोपयुज्यते इत्येव उक्तं किल किम् इदं ब्रह्मणा सम्बद्धं वा अन्येन सम्बद्धं वा इति न निश्चेतुं शक्यते जगतः कश्चित् कर्ता कश्चिद्वा केचिद्वा कर्ता वा कर्तारो वा चेतनाः भवितुमर्हन्ति एतावद् अनुमानेन साधयितुं शक्यते सः एको वा अनेके वा इत्यादिकं न ज्ञायते इत्येव तस्मात् यथावत् स्वरूपाधिगमाय वेदान्तवाक्यमेव आश्रयणीयं तस्मात् वेदान्तवाक्यमेव प्रमाणम् इति किमर्थं तर्हि इदं सूत्रं यावता पूर्वसूत्रे एव एवं जातीयकं शास्त्रम् उदाहृता शास्त्रयोनित्वं ब्रह्मणो दर्शितं न किमर्थम् इदं सूत्रं किमर्थं दर्शितम् इत्यन्वयो न इदं सूत्रं किमर्थं पूर्वसूत्रे जन्माद्यस्य यतः इति सूत्रे एव इदं शास्त्रम् उदाहृतं खलु यतो वा इमानि भूतानि इति शास्त्रम् उदाहृता शास्त्रयोनित्वं ब्रह्मणो दर्शितं किल विचारोऽपि तत्र प्रदर्शितः किल सत्यं सर्वोऽपि विचारः प्रदर्शितः उच्यते तत्र पूर्वसूत्राक्षरेण स्पष्टं शास्त्रस्य अनुपादानात् पश्यन्तु पूर्वसूत्राक्षरेण अक्षरेण नाम पूर्वसूत्रघटकपदैः जन्माद्यस्य यतः इति लक्षणमुक्तं तत्र शास्त्रं प्रमाणं तत्र वस्तुगत्या तत् सूत्रं लक्षणतात्पर्यकं भोः प्रमाणप्रदर्शनार्थं तत् सूत्रं नास्ति लक्षणप्रदर्शनाय एव तत् सूत्रं परन्तु लक्षणप्रदर्शनमुखेन किमपि प्रमाणं सूचयेत् खलु सूत्रकारः तर्हि तत्र यदि किञ्चित् शास्त्रं सूत्रकारेण दर्शितं स्यात् तर्हि अस्माकं शङ्का न भवेत् परन्तु किमपि शास्त्रं तत्र न दर्शितं वेदान्तवाक्यं किमपि न दर्शितं तर्हि इदम् अनुमानम् इति नैयायिकानां प्रसिद्धं तस्मात् सूत्रकारेण लक्षणप्रदर्शनकाले लक्षणतात्पर्यकेण सूत्रेण सूचितं प्रमाणम् अनुमानमेव स्यात् इति शङ्का भवति अतः उच्यते तत्र पूर्वसूत्राक्षरेण स्पष्टं शास्त्रस्य अनुपादानात् जगतो जन्मादि केवलम् अनुमानमुपन्यस्तम् इति आशङ्केत जन्मादिसूत्रेण केवलम् अस्तु मया पुनः उच्यते जन्मादिसूत्रं प्रमाणप्रदर्शनाय नास्ति लक्षणप्रदर्शनाय एव परन्तु लक्षणप्रदर्शनद्वारा सूचितं प्रमाणं किम् अनुमानमेव इति खलु प्रतीयते इति आशङ्केत
ताम् आशङ्कां निवर्तयितुं सूत्रं प्रववृते ताम् आशङ्कां निवर्तयितुं भाष्यकारेण वक्तव्यं सर्वं तत्रैव उक्तं परन्तु भाष्यकारेण किं कृत्वा उक्तं सूत्रकारेण अत्र वक्ष्यते तन्मनसि निधाय भाष्यकारैः तत्र वक्तव्यं सर्वं तत्रैव उक्तम् इति अधिकरणे कृतस्य विचारस्य सङ्गतिः एवं वर्तते ताम् आशङ्कां निवर्तयितुं सूत्रकारः इदानीमेव प्रवृत्तः अस्ति सूत्रं प्रववृते शास्त्रयोनित्वात् इति शास्त्रयोनित्वादिसूत्रं जातं तर्हि अत्र इदानीं वर्णकद्वयम् इति खलु द्वितीये वर्णके अधिकरणरचना कथं कर्तव्या इत्युक्ते ब्रह्म शास्त्रैकवेद्यम् इति एतत् प्रतिपादकत्वेन प्रतीयमानानि श्रुतिवाक्यानि द्वितीयवर्णके विषयः ब्रह्मणः शास्त्रैकवेद्यत्वप्रतिपादकानि श्रुतिवाक्यानि द्वितीये वर्णके विषयीकर्तव्यानि तं त्वौपनिषदं पुरुषं पृच्छामि इत्यादीनि औपनिषदं पुरुषं पृच्छामि सर्वं वाक्यं सावधारणम् इति न्यायेन औपनिषदम् इत्यस्य कोऽर्थः उपनिषद्वेद्यम् इत्यर्थः उपनिषद्वेद्यम् इत्यत्र किञ्चित् अवधारणं कर्तव्यम् उपनिषदैकवेद्यम् अन्यथा मानान्तरेणापि वेद्यते चेत् उपनिषद्वेद्यम् इति कथनं व्यर्थं स्यात् वैयाकरणाः वदन्ति खलु तद्वत् व्यर्थं सत् ज्ञापयति उपनिषदैकवेद्यम् इति तत्र तात्पर्यमस्ति इति औपनिषदं पुरुषम् अन्यथा पुरुषं पृच्छामि इति पर्याप्तम् औपनिषदं पुरुषम् इति किमर्थम् उक्तम् इत्युक्ते उपनिषदैकवेद्यम् इति तात्पर्यं लभ्यते तथा च तादृशं वाक्यं विषयः एतादृशं वाक्यं ब्रह्मणः उपनिषदैकवेद्यत्वं प्रतिपादयति न वा इति सन्देहः न प्रतिपादयति इति पूर्वपक्षः प्रतिपादयति इति सिद्धान्तः एवं रीत्या अधिकरणं योजनीयमस्ति न प्रतिपादयति इति पूर्वपक्षे काचन युक्तिरपेक्षते इत्युक्ते युक्तिः अपि इयमेव भाष्यकारैः सा तस् युक्त्यादिकं सर्वं पूर्वाधिकरणे एव प्रदर्शितम् इदं वाक्यं तं तु औपनिषदं पुरुषं पृच्छामि इति वाक्यं ब्रह्मणः उपनिषदैकवेद्यत्वं प्रतिपादयति वा न वा न प्रतिपादयति कुतः ब्रह्मणः सिद्धवस्तुत्वेन सिद्धे वस्तुनि मानान्तराणामपि सावकाशत्वेन अनुमानगम्यत्वमपि भवितुमर्हति ब्रह्मणः इति कृत्वा अनुमानगम्यत्वमपि भवितुमर्हति इति कृत्वा एतेन वाक्येन उपनिषदैकवेद्यत्वं प्रतिपादयितुं न शक्यते इति पूर्वपक्षं प्रापय्य निराकरणं कर्तव्यं तथा नास्ति सिद्धवस्तुत्वेपि अनुमानगम्यत्वं ब्रह्मणो न भवति कुतः इत्युक्ते अनुमानस्य कीदृशी गतिः इति तत्र उक्ताः युक्तयः प्रदर्शनीयाः अनुमानेन यथावत् स्वरूपं नैव प्रतिपादयितुं शक्यते इति वक्तव्यं सर्वं तत्रैव समाप्तं तदिदानीम् अनुसन्धेयम् एवञ्च अस्य अधिकरणस्य द्वितीयवर्णके कर्तव्यो विचारः छात्रानुग्रहाय भाष्यकारैः पूर्वमेव प्रदर्शितः इव अस्ति जन्माद्यधिकरणे एव अत्रत्य विचारः सर्वोपि प्रदर्शितः इव यतः सा शङ्का झटिति पुरस्फूर्तिका वर्तते तस्य उत्तरम् अस्माभिर्नोच्यते चेत् अग्रे छात्राः न शृणुयुः इति भाष्यकारैः तत्सर्वं तत्र प्रदर्शितम् इत्येव अतः इदानीं विस्तरेण न लिख्यते एवञ्च वर्णकद्वयं सूत्रस्य द्वेधा योजना द्वयमपि स्वीकर्तव्यमेव विचारद्वयमपि स्वीकर्तव्यमेव इति सूत्रं शास्त्रयोनित्वादिति जातम् इदानीं समन्वयाधिकरणम् आरभ्यते कथं पुनर्ब्रह्मणः शास्त्रप्रमाणकत्वम् उच्यते पश्यतु द्वितीयवर्णकात् सङ्गतिः पुनः आक्षेपिकी सङ्गतिः शास्त्रप्रमाणकत्वम् इदानीमेव उक्तं कथम् आक्षेपः क्रियते नैव सम्भवति कुतो न सम्भवति इत्युक्ते अनेके प्रश्नाः तत्र नित्यशुद्धबुद्धमुक्तस्वभावं ब्रह्मशास्त्रेण प्रतिपाद्यते इति भवता वक्तव्यं शास्त्रवाक्यं श्रुत्वा उपनिषद्वाक्यं श्रुत्वा ब्रह्म इति किञ्चित् प्रतीयते
तदङ्गीकुर्मः परन्तु कीदृशे ब्रह्मणि शास्त्रस्य प्रामाण्यं वक्तव्यं नित्यशुद्धबुद्धमुक्तस्वभावे सर्वज्ञे सर्वजगत्कारणे ब्रह्मणि शास्त्रं प्रमाणम् इति किल इदानीं शास्त्रयोनित्वाधिकरणे द्वितीयवर्णके समर्थितं भवति तदाक्षिप्यते एवं वक्तुं न शक्यते ब्रह्मणः शास्त्रप्रमाणकत्वं वक्तुं न शक्यते कथं पुनर्ब्रह्मणः शास्त्रप्रमाणकत्वम् उच्यते यावता आम्नायस्य क्रियार्थत्वात् आनर्थक्यमतदर्थानाम् इति क्रियापरत्वं शास्त्रस्य प्रदर्शितम् अतो वेदान्तानाम् आनर्थक्यम् अक्रियार्थत्वात् अवगतं वा जैमिनिना प्रदर्शितम् आम्नायस्य वेदस्य अत्र जैमिनीयमीमांसायां पूर्वमीमांसायाम् अर्थवादाधिकरणम् इति एकम् अधिकरणं तस्मिन् अधिकरणे पूर्वपक्षसूत्रमिदं तत्र पूर्वपक्षसूत्रं चेत् अत्र प्रमाणं न भवति खलु इत्युक्ते तथा न पूर्वपक्षसूत्रेपि अयम् अंशः प्रामाणिकः अस्ति अत्र किमुच्यते आम्नायस्य क्रियार्थत्वात् आनर्थक्यम् अतदर्थानाम् आम्नायो वेदः वेदस्य क्रियार्थत्वात् क्रियैकतात्पर्यकत्वात् क्रियायामेव तात्पर्यं सिद्धे वस्तुनि तात्पर्यं न भवति इति कृत्वा इति वेदान्तवाक्यानां विषये तैः नोक्तम् अर्थवादवाक्यानां विषये उक्तं तत्र अधिकरणस्वरूपं वदामि तदादौ वक्तव्यं तदा एव इदं बोधयितुं शक्यते अर्थवादाधिकरणम् इति एकम् अधिकरणं पूर्वमीमांसायां तत्र सर्वे अर्थवादाः विषयाः तानि अधिकृत्य विचारः क्रियते अर्थवादवाक्यानां प्रामाण्यम् अस्ति न वा अर्थवादवाक्यानां प्रामाण्यम् अस्ति न वा इति जैमिनिना विचारः प्रदर्शितः तत्र पूर्वपक्षः अर्थवादवाक्यानां प्रामाण्यं न भवति विधिवाक्यानां निषेधवाक्यानामेव प्रामाण्यं वक्तव्यं यतः विधिवाक्येन धर्मप्रमा जायते निषेधवाक्येन अधर्मप्रमा जायते धर्मप्रमा च अधर्मप्रमा च अपेक्षते अनुष्ठानाय परिवर्जनाय च धर्मप्रमा धर्मस्य अनुष्ठानाय अपेक्षते अधर्मप्रमा अधर्मस्य परिवर्जनाय अपेक्षते तस्मात् धर्माधर्मप्रमाजनकानि वाक्यानि विधिवाक्यानि निषेधवाक्यानि च भवन्ति अर्थवादवाक्येन किमपि धर्मप्रमा न जायते अधर्मप्रमा अपि न जायते इति कृत्वा अर्थवादवाक्यानां प्रामाण्यमेव नास्ति इति पूर्वपक्षः प्रदर्श्यते तत् पूर्वपक्षप्रदर्शनार्थं सूत्रम् आम्नायस्य क्रियार्थत्वात् आनर्थक्यम् अतदर्थानाम् वायुर्वै क्षेपिष्ठा देवता इत्यादि वाक्यानि अर्थवादवाक्यानि विषयः तत्र कापि क्रिया न प्रतिपाद्यते वायुः क्षिप्रगामिनी काचन देवता भवति इत्यादि किमपि कथा उच्यते तत्र किमपि कापि क्रिया न प्रतिपाद्यते तस्मात् एतेषां वाक्यानाम् आनर्थक्यमेव वैयर्थ्यमेव आम्नायस्य क्रियार्थत्वात् आनर्थक्यम् अतदर्थानां तस्माद् अनित्यमुच्यते पूर्णं सूत्रं तस्मात् अनित्यमुच्यते अनित्यं नाम वेदप्रामाण्यं अनित्यं भवति वेदप्रामाण्यम् अनित्यं भवति इत्युक्ते अवच्छेदकावच्छेदेन न भवति इत्यर्थः वेदस्य प्रामाण्यं भवति इत्युक्ते विधिवाक्यानां निषेधवाक्यानां प्रामाण्यं भवति इत्यर्थः अन्येषां तु न भवति इति पूर्वपक्षः व्याप्तं वेदस्य प्रामाण्यम् अनित्यं नाम सर्वत्र सर्वेषु वेदवाक्येषु प्रामाण्यं नास्त्येव इति पूर्वपक्षं विधाय जैमिनिना सिद्धान्तः कृतः कः सिद्धान्तः विधिना त्वेकवाक्यत्वात् स्तुत्यर्थेन विधीनां स्युः विधिना त्वेकवाक्यत्वात् स्तुत्यर्थेन विधीनां स्युः तदपि अत्र उदाहरणं सूत्रम् इदं तत्र जैमिनेः सिद्धान्तसूत्रं कथमुक्तम् अर्थवादवाक्यानामपि प्रामाण्यं भवत्येव कथं विधिना एकवाक्यत्वात् विधीनां स्तुत्यर्थत्वेन
विधीनां स्तुत्यर्थत्वेन विधिना एकवाक्यत्वात् इति सूत्रे अन्वयः कोऽर्थः विधेः इति न विधि न न न विधीनाम् इत्युक्ते विधेयानाम् इत्यर्थः विधीनां स्तुत्यर्थत्वेन इत्युक्ते विधीयते इति विधिः विधेयम् इत्यर्थः विधेयानां स्तुत्यर्थत्वेन विधिना सह अर्थवादवाक्यानाम् एकवाक्यता कर्तव्या एवञ्च अर्थवादवाक्यानां स्वातन्त्र्येण किञ्चित् अर्थप्रतिपादकत्वाभावेपि विधिवाक्यस्य क्रियापरत्वमस्ति किल तर्हि क्रियातात्पर्यकानि यानि विधिवाक्यानि तैः सह एकवाक्यतां प्राप्य अर्थवादवाक्यानामपि प्रामाण्यं भवत्येव इति सिद्धान्तसूत्रं च प्रवृत्तं तत्र निषेधवाक्यानामपि उपलक्षणमिदं विधिवाक्येन वा निषेधवाक्येन वा सह तत्सन्निधौ पठितानि वाक्यानि एकवाक्यतां प्राप्नुवन्ति तथा च एकवाक्यतां प्राप्य तेषां प्रामाण्यं भवत्येव शङ्का आपातता इति नास्ति अर्थवादवाक्यं स्वतन्त्रं वाक्यं भवति क्रियां न प्रतिपादयति तर्हि अप्रामाण्यमित्येव क्रियापरत्वे खलु प्रामाण्यं भवति नो चेत् अप्रामाण्यमित्येव तदेव सिद्धान्तिना उक्तम् एवञ्च किं भवति अनेन विचारप्रदर्शनेन जैमिनि किम् उक्तवान् वेदवाक्यानां क्रियापरत्वम् इति अंशः न त्यक्तः अर्थवादवाक्यानां क्रियापरत्वं मास्तु तथापि प्रामाण्यं वदामि इति नोक्तवान् क्रियापरत्वं नास्ति चेत् कथं प्रामाण्यं क्रियापरेण वाक्येन एकवाक्यतां प्राप्य प्रामाण्यमित्येव उक्तवान् एवञ्च क्रियापरत्वं नास्ति चेदपि प्रामाण्यं भवति इति न वदति किल जैमिनिः एवं तथा च अक्रियापराणां क्रियातात्पर्यरहितानां वाक्यानाम् अप्रामाण्यम् इत्ययम् अंशः अनेन विचारेण जैमिनिना उपस्थापितः वर्तते तद्दृष्ट्या पश्यामश्चेत् वेदान्तवाक्यानामपि अप्रामाण्यमेव क्रियातात्पर्यकत्वाभावात् क्रियां न प्रतिपादयति भवता उच्यते श्रोतव्यो मन्तव्यः इति वाक्येन श्रवणादिक्रिया प्रतिपाद्यते खलु इति तदपि किमर्थं साक्षात् न सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यनेन तादृशं वाक्यं स्वीकर्तव्यम् अन्ततो गत्वा किं महावाक्यं क्रियां प्रतिपादयति वा अन्येषां सर्वेषां वेदान्तवाक्यानां महावाक्ये एव पर्यवसानं महावाक्यं कामपि क्रियां प्रतिपादयति वा नास्ति पश्यन्तु कर्मकाण्डे यानि वाक्यानि तेषां वाक्यानां क्रियायां पर्यवसानं भवति विधिवाक्यानां क्रियायां पर्यवस्यत् यत् वाक्यं विधिवाक्यं वा निषेधवाक्यं वा तत्र एकवाक्यतां भजन्ते अन्यानि वाक्यानि इति कृत्वा तेषां सर्वेषाम् अन्ततो गत्वा क्रियापरत्वं लभ्यते उपनिषद्वाक्यानां का गतिः इत्युक्ते उपनिषद्वाक्यानि सर्वाणि अन्ततो गत्वा महावाक्यस्य पृष्ठतः एकवाक्यतां प्राप्य गच्छन्ति महावाक्यं कामपि क्रियां प्रतिपादयति वा नास्ति मया किमर्थम् एतावत् दूरम् उच्यते इत्युक्ते कश्चित् बालः शङ्केत वेदान्तेपि काचन क्रिया तत्र प्रतिपाद्यते खलु श्रवणं प्रतिपाद्यते मननं प्रतिपाद्यते उपासनं प्रतिपाद्यते तर्हि क्रियापरत्वं क्रियापराणि वाक्यानि भवन्ति तावन्मात्रेण समग्रस्य वेदान्तस्य प्रामाण्यं न सिद्ध्यति कुतः इत्युक्ते समग्रस्य वेदान्तवाक्यस्य अन्ततो गत्वा महावाक्यार्थे तात्पर्यम् इति वर्तते महावाक्यस्य शेषभूतान्येव अन्यानि वाक्यानि अवान्तरवाक्यानि इति वदामः यथा कथञ्चित् शेषभूतानि तर्हि महावाक्यं कामपि क्रियां प्रतिपादयति वा इति द्रष्टव्यं कामपि क्रियां न प्रतिपादयति तर्हि अक्रियातात्पर्यकेण महावाक्येन एकवाक्यतापन्नानाम् अन्येषामपि वाक्यानाम् इयमेव गतिः पर्यवस्यति इति स्थिते वेदान्तवाक्यानाम् अन्ततो गत्वा क्रियातात्पर्यकत्वाभावः सिद्धः तथा सति प्रामाण्यं नैव भवति इति पूर्वपक्षः अभिप्रायः अवगम्यते पूर्वपक्षस्य अस्ति इति क्रिया न तत्र क्रिया इति परिभाषा पाणिनेः परिभाषा सा अस्ति इति अत्र
आम्नायस्य क्रियार्थत्वादित्यस्य अनुष्ठेयक्रियार्थत्वादित्यर्थः। आम्नायस्य क्रियार्थत्वादि सूत्रे क्रियाशब्देन अनुष्ठेयक्रिया उच्यते, तिङन्तम् इति न। तिङन्तप्रतिपाद्यं सर्वम् अनुष्ठेयक्रिया न। जानाति इति क्रियापदम् इति वदामः, परन्तु अनुष्ठेयक्रिया कापि प्रतिपाद्यते वा? जानाति, इच्छति, तत्र क्रिया इति व्यवहारः पाणिनेः परिभाषा। कर्म इति उच्यते खलु, कर्मकारकं, तद् चलनं भवति वा तत्र? परिभाषा भोः। तिङन्तेन क्रिया प्रतिपाद्यते इत्युक्ते अनुष्ठेयक्रिया प्रतिपाद्यते इत्यर्थो न। तत् वाक्यस्य पूर्त्यर्थं किमपि तिङन्तम् अध्यार्तव्यम् इति अर्थं, तदर्थम् उच्यते। तिङन्तेन क्रिया प्रतिपाद्यते इत्यत्र क्रियाशब्दः पारिभाषिकः इति वदामि। अत्र तु अनुष्ठेयक्रिया इति वक्तव्यम्। अनुष्ठेयक्रिया सा न भवति। अस्ति इत्युक्ते का अनुष्ठेयक्रिया उक्ता? न भवति। अस्ति, भवति, जानाति, इच्छति, न भवति। तदन्यत् दीपिकायां विद्यमानः विचारः प्राभाकराणां विषयः, तत्र सिद्धवस्तुनि शक्तिगृहो न भवति इति सः अन्यः विषयः। तदपि अत्र अपेक्ष्यते, सोऽपि अंशः अत्र अनुकूल एव। प्राभाकरोपि अत्र पूर्वपक्षं करोति, भाट्टोपि पूर्वपक्षं करोति। अत्र समापयामि। अस्य पूर्वपक्षस्य विस्तरेण उपपादनं कर्तव्यम् इतोपि। तदारभ्यते चेत् अद्य न समाप्यते, श्वः विस्तरेण पश्यामः।